या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु मां या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु मां या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः
या देवी सर्वभूतेषु मां चन्द्रघण्टा या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमो या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमो या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमो या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमो या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमो या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमो या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमो या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमो या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमो या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमो या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमो या देवी सर्वभूतेषु मां चन्द्रघण्टा या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमो या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमो या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमो या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमो या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमो या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमो या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमो या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमो या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमो या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमो या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमो या देवी सर्वभूतेषु मां चन्द्रघण्टा या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमो या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमो
या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता
नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमो। या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता, नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमो। या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता, नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमो। या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता, नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमो। या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता, नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमो। या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता, नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमो। या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता, नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमो। या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता, नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमो। या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता, नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमो। या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता, नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमो। या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता, नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमो। या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता, नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमो। या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता, नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमो। या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता, नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमो। या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता, नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमो। या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता, नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमो। या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता, नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमो। या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता, नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमो। या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता, नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमो। या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता, नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमो। या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता, नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमो। या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता, नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमो। या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता, नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमो। या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता, नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमो। या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता,
नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु मां चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः।